ॐ महिषमर्दिन्या कवचस्य भगवान् महाकाल ऋषिः। अनुष्टुप् छन्दः। आद्याशक्तिः। महिषमर्दिनी देवता। चतुर्वर्गफलाप्त्यर्थे विनियोगः। अथ वक्षे महेशानि कवचं सर्वकामदं यस्य प्रसादमासाद्य भवेत् साक्षात् सदाशिवः। ओंकारो पूर्वमुच्चार्य मन्त्रे मन्त्रस्य सिद्धये प्रपठेत् कवचं नित्यं मन्त्रवर्णस्य सिद्धये। क्लीं पातु मस्तके देवी कामिनी कामदायिनी मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी। हिकारे पातु वदने हिङ्गुलासुरनायिका शकारे पातु मां श्वेता जिह्वायां चापराजिता। मकारे पातु मां देवी मर्दिनी सुरनायिका दिकारे पातु मां देवी सावित्री फलदायिनी। निकारे पातु मां नित्यां हृदये पाशपार्श्वयोः नाभोलिङ्गे गुदे कण्ठे कर्णयोस्पृष्ठयोस्तथा शिखायां कवचे पातु मुष्वजङ्घायुगे तथा सर्वाङ्गे पातु मां स्वाहा सर्वशक्तिसमन्विता। कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी। दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी। मर्दिनी पातु मां सततं मर्दिनी रक्षये सदा। राजस्थाने तथा दुर्गे सिंहव्याघ्रभयादिषु श्मशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यतः। दुर्गा पातु सदा देवी आर्या पातु सदा शिवा। प्रभा पातु महेशानी गगने पातु सर्वदा। नन्दिनी पातु सततं मुद्रा पातु सदा मम। कृत्तिका पातु सततं भयापा सर्वदावतु। प्रभा पातु महामाया माया पातु सदा मम। नन्दिनी पातु सततं सुप्रभा सर्वदावतु। विजया पातु सर्वत्र देव्याङ्गे नमशक्तयः। शक्तयः पातु सततं मुद्रा पातु सदा मम। जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा। डाकिन्या पातु सततं सिद्धा पातु सदा मम। सर्वत्र सर्वदा पातु देवी महिषमर्दिनी। इति ते कवचं दिव्यं कथितं सर्वकामदं यत्र तत्रेण वक्तव्यं गोपितव्यं प्रयत्ततः। गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं। सर्वत्र सुलभा विद्या कवचं दुर्लभं महत्। शठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनाङ्गे शक्तिरिक्ताङ्गे क्रूरे मिथ्यातिभाषिणी। नस्तव्यं दर्शये दिव्यं कवचं सुरदुर्लभं यत्र तत्र न वक्तव्यं शङ्करेण च भाषितं। तत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयक्रमात्। मन्त्रापरामुखायान्ति शापं दत्त्वा सुदारुणम् अशुभं च भवेत् तस्य तस्माद्यत्रेण गोपतेद। गोरोचने कुङ्कुमेन भूर्जपत्रे महेश्वरे लिखित्वा शुभयोगेन ब्रह्मेन्द्रे वैधृतौ तथा। युष्मा सिद्धयोगे च बालवे कौपले विपा वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ। उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च अश्विभ्यां वाथ रोहिण्यां तृतीयां नवमे तिथौ। अष्टम्यां च चतुर्दश्यां षष्ट्यां वा पञ्चमी तिथौ। अमयां वा पूर्णिमायां निशायां प्रान्तरे तथा एकलिङ्गे श्मशाने च। शून्यगारे शिवालये। गुरूणां वैष्णवैर्वापि स्वयंभूकुसुमैस्तथा। शुक्लैर्वा रक्तकुसुमैश्च चन्दले रक्तसंयुतैः शवाङ्गारार्चिता वस्त्रे लिखित्वा धारयेत् पुनः। तस्य सर्वार्थसिद्धिः स्यात् शङ्करेण वभाषितम्। कुमारीं पूजयित्वा च देवीसूक्तं निवेद्य च पठित्वा पूजयेन् विद्वान् धनवेदान् वेदपारगान्। अखेटकमुखाख्यानं कुमार्येव निनत्रयम्। तदाधारेन्महारक्षां कवचं सर्वकामदं। नाधयो व्याधयत्तस्य दुःखशक्तेर्भयं क्वचित्। वादिमुको भवेद्दृष्ट्वा राजा च सेवकायते। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेद्धविष्यासि रात्रौ शक्तिपरायणः। षट्सहस्रप्रमाणेन प्रत्यहं प्रजये सदा। षड्मासैर्वा त्रिभिर्मासैर्विबद्धो भवति ध्रुवम्। अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात्। आरोग्ये बलवांश्चैव राजाता दासतामियात्। रजस्वलाभगे नित्यं जपद् विद्वांसमाहितः। एवं वः कुरुते धीमान् स एवं श्री सदाशिवः। इति श्रीविश्वसारतन्त्रे महिषामर्दिन्यां कवचं सम्पूर्णम्। ॐ महिषमर्दिन्या कवचस्य भगवान् महाकाल ऋषिः। अनुष्टुप् छन्दः। आद्याशक्तिः। महिषमर्दिनी देवता। चतुर्वर्गफलाप्त्यर्थे विनियोगः। अथ वक्षे महेशानि कवचं सर्वकामदं। यस्य प्रसादमासाद्य भवेत् साक्षात् सदाशिवः। ओंकारो पूर्वमुच्चार्य मन्त्रे मन्त्रस्य सिद्धये प्रपठेत् कवचं नित्यं मन्त्रवर्णस्य सिद्धये। क्लीं पातु मस्तके देवी कामिनी कामदायिनी। मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी। हिकारे पातु वदने हिङ्गुलासुरनायिका। शकारे पातु मां श्वेता जिह्वायां चापराजिता। मकारे पातु मां देवी मर्दिनी सुरनायिका। दिकारे पातु मां देवी सावित्री फलदायिनी। निकारे पातु मां नित्यां हृदये पाशपार्श्वयोः। नाभोलिङ्गे गुदे कण्ठे कर्णयोस्पृष्ठयोस्तथा। शिखायां कवचे पातु मुष्वजङ्घायुगे तथा। सर्वाङ्गे पातु मां स्वाहा सर्वशक्तिसमन्विता। कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी। दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी। मर्दिनी पातु मां सततं मर्दिनी रक्षये सदा। राजस्थाने तथा दुर्गे सिंहव्याघ्रभयादिषु। श्मशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यतः। दुर्गा पातु सदा देवी आर्या पातु सदा शिवा। प्रभा पातु महेशानी गगने पातु सर्वदा। नन्दिनी पातु सततं मुद्रा पातु सदा मम। कृत्तिका पातु सततं मया पा सर्वदावतु। प्रभा पातु महामाया माया पातु सदा मम। नन्दिनी पातु सततं सुप्रभा सर्वदावतु। विजया पातु सर्वत्र देव्याङ्गे नमशक्तयः। शक्तयः पातु सततं मुद्रा पातु सदा मम। जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा। डाकिन्या पातु सततं सिद्धा पातु सदा मम। सर्वत्र सर्वदा पातु देवी महिषमर्दिनी। इति ते कवचं दिव्यं कथितं सर्वकामदं। यत्र तत्रेण वक्तव्यं गोपितव्यं प्रयत्ततः। गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं। सर्वत्र सुलभा विद्या कवचं दुर्लभं महत्। शठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनाङ्गे शक्तिरिक्ताङ्गे क्रूरे मिथ्यातिभाषिणी। नस्तव्यं दर्शये दिव्यं कवचं सुरदुर्लभं। यत्र तत्र न वक्तव्यं शङ्करेण च भाषितं। तत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयक्रमात्। मन्त्रापरामुखायान्ति शापं दत्त्वा सुदारुणम्। अशुभं च भवेत् तस्य तस्माद्यत्रेण गोपतेद। गोरोचने कुङ्कुमेन भूर्जपत्रे महेश्वरे। लिखित्वा शुभयोगेन ब्रह्मेन्द्रे वैधृतौ तथा। युष्मा सिद्धयोगे च बालवे कौपले विपा। वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ। उत्तरात्र योगेषु तथा पूर्वात्रयेषु च। अश्विभ्यां वाथ रोहिण्यां तृतीयां नवमे तिथौ। अष्टम्यां च चतुर्दश्यां षष्ट्यां वा पञ्चमी तिथौ। अमयां वा पूर्णिमायां निशायां प्रान्तरे तथा। एकलिङ्गे श्मशाने च शून्यगारे शिवालये। गुरूणां वैष्णवैर्वापि स्वयंभू कुसुमैस्तथा। शुक्लैर्वा रक्तकुसुमैश्च चन्दले रक्तसंयुतैः। शवाङ्गारार्चिता वस्त्रे लिखित्वा धारयेत् पुनः। तस्य सर्वार्थसिद्धिः स्यात् शङ्करेण वभाषितं। कुमारीं पूजयित्वा च देवीसूक्तं निवेद्य च। पठित्वा पूजयेन् विद्वान् धनवेदान् वेदपारगान्। अखेटकमुखाख्यानं कुमार्येव निनत्रयम्। तदा धारेन्महारक्षां कवचं सर्वकामदं। नाधयो व्याधयत्तस्य दुःखशक्तेर्भयं क्वचित्। वादिमुको भवेद्दृष्ट्वा राजा च सेवकायते। मासमेकं पठेद्यस्तु प्रत्यहं नियतशुचिः। दिवा भवेद्धविष्यासि रात्रौ शक्तिपरायणः। षट्सहस्रप्रमाणेन प्रत्यहं प्रजये सदा। षड्मासैर्वा त्रिभिर्मासैर्विबद्धो भवति ध्रुवम्। अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात्। आरोग्ये बलवांश्चैव राजाता दासतामियात्। रजस्वलाभगे नित्यं जपति विद्वां समाहितः। एवं वः कुरुते धीमान् स एवं श्री सदाशिवः। इति श्री विश्वसारतन्त्रे महिषामर्दिन्यां कवचं सम्पूर्णम्। ॐ महिषमर्दिन्या कवचस्य भगवान् महाकाल ऋषिः। अनुष्टुप् छन्दः। आद्याशक्तिः। महिषमर्दिनी देवता। चतुर्वर्गफलाप्त्यर्थे विनियोगः। अथ वक्षे महेशानि कवचं सर्वकामदं। यस्य प्रसादमासाद्य भवेत् साक्षात् सदाशिवः। ओंकारो पूर्वमुच्चार्य मन्त्रे मन्त्रस्य सिद्धये। प्रपठेत् कवचं नित्यं मन्त्रवर्णस्य सिद्धये। क्लीं पातु मस्तके देवी कामिनी कामदायिनी। मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी। हिकारे पातु वदने हिङ्गुलासुरनायिका। शकारे पातु मां श्वेता जिह्वायां चापराजिता। मकारे पातु मां देवी मर्दिनी सुरनायिका। दिकारे पातु मां देवी सावित्री फलदायिनी। निकारे पातु मां नित्यां हृदये पाशपार्श्वयोः नाभोलिङ्गे गुदे कण्ठे कर्णयोस्पृष्ठयोस्तथा शिखायां कवचे पातु मुष्वजङ्घायुगे तथा सर्वाङ्गे पातु मां स्वाहा सर्वशक्तिसमन्विता। कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी। दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी। मर्दिनी पातु मां सततं मर्दिनी रक्षये सदा। राजस्थाने तथा दुर्गे सिंहव्याघ्रभयादिषु श्मशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यतः दुर्गा पातु सदा देवी आर्या पातु सदा शिवा। प्रभा पातु महेशानी गगने पातु सर्वदा। नन्दिनी पातु सततं मुद्रा पातु सदा मम। कृत्तिका पातु सततं मया पा सर्वदावतु। प्रभा पातु महामाया माया पातु सदा मम। नन्दिनी पातु सततं सुप्रभा सर्वदावतु। विजया पातु सर्वत्र देव्याङ्गे नमशक्तयः। शक्तयः पातु सततं मुद्रा पातु सदा मम। जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा। डाकिन्या पातु सततं सिद्धा पातु सदा मम। सर्वत्र सर्वदा पातु देवी महिषमर्दिनी। इति ते कवचं दिव्यं कथितं सर्वकामदं। यत्र तत्रेण वक्तव्यं गोपितव्यं प्रयत्ततः। गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं। सर्वत्र सुलभा विद्या कवचं दुर्लभं महत्। शठाय भक्तिहीनाय निन्दकाय महेश्वरे। न्यूनाङ्गे शक्तिरिक्ताङ्गे क्रूरे मिथ्यातिभाषिणी। नस्तव्यं दर्शये दिव्यं कवचं सुरदुर्लभं। यत्र तत्र न वक्तव्यं शङ्करेण च भाषितं। तत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयक्रमात्। मन्त्रा परामुखायान्ति शापं दत्त्वा सुदारुणम्। अशुभं च भवेत् तस्य तस्माद्यत्रेण गोपतेद। गोरोचने कुङ्कुमेन भूर्जपत्रे महेश्वरे लिखित्वा शुभयोगेन ब्रह्मेन्द्रे वैधृतौ तथा। युष्मा सिद्धयोगे च बालवे कौपले विपा। वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ। उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च अश्विभ्यां वाथ रोहिण्यां तृतीयां नवमे तिथौ। अष्टम्यां च चतुर्दश्यां षष्ट्यां वा पञ्चमी तिथौ। अमयां वा पूर्णिमायां निशायां प्रान्तरे तथा। एकलिङ्गे श्मशाने च शून्यगारे शिवालये। गुरूणां वैष्णवैर्वापि स्वयंभूकुसुमैस्तथा। शुक्लैर्वा रक्तकुसुमैश्च चन्दले रक्तसंयुतैः। शवाङ्गारार्चिता वस्त्रे लिखित्वा धारयेत् पुनः। तस्य सर्वार्थसिद्धिः स्यात् शङ्करेण वभाषितम्। कुमारीं पूजयित्वा च देवसूक्तं निवेद्य च। पठित्वा पूजयेन् विद्वान् धनवेदान् वेदपारगान्। अखेटकमुखाख्यानं कुमार्येव निनत्रयम्। तदाधारेन्महारक्षां कवचं सर्वकामदं। नाधयो व्याधयत्तस्य दुःखशक्तेर्भयं क्वचित्। वादिमुको भवेद्दृष्ट्वा राजा च सेवकायते। मासमेकं पठेद्यस्तु प्रत्यहं नियतशुचिः। दिवा भवेद्धविष्यासि रात्रौ शक्तिपरायणः। षट्सहस्रप्रमाणेन प्रत्यहं प्रजये सदा। षड्मासैर्वा त्रिभिर्मासैर्विबद्धो भवति ध्रुवम्। अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात्। आरोग्ये बलवांश्चैव राजाता दासतामियात्। रजस्वलाभगे नित्यं जपद् विद्वांसमाहितः। एवं वः कुरुते धीमान् स एवं श्री सदाशिवः। इति श्रीविश्वसारतन्त्रे महिषामर्दिन्यां कवचं सम्पूर्णम्। ॐ महिषमर्दिन्या कवचस्य भगवान् महाकाल ऋषिः। अनुष्टुप् छन्दः। आद्याशक्तिः। महिषमर्दिनी देवता। चतुर्वर्गफलाप्त्यर्थे विनियोगः। अथ वक्षे महेशानि कवचं सर्वकामदं। यस्य प्रसादमासाद्य भवेत् साक्षात् सदाशिवः। ओंकारो पूर्वमुच्चार्य मन्त्रे मन्त्रस्य सिद्धये प्रपठेत् कवचं नित्यं मन्त्रवर्णस्य सिद्धये। क्लीं पातु मस्तके देवी कामिनी कामदायिनी। मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी। हिकारे पातु वदने हिङ्गुलासुरनायिका। शकारे पातु मां श्वेता जिह्वायां चापराजिता। मकारे पातु मां देवी मर्दिनी सुरनायिका। दिकारे पातु मां देवी सावित्री फलदायिनी। निकारे पातु मां नित्यां हृदये पाशपार्श्वयोः। नाभोलिङ्गे गुदे कण्ठे कर्णयोस्पृष्ठयोस्तथा। शिखायां कवचे पातु मुष्वजङ्घायुगे तथा। सर्वाङ्गे पातु मां स्वाहा सर्वशक्तिसमन्विता। कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी। दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी। मर्दिनी पातु मां सततं मर्दिनी रक्षये सदा। राजस्थाने तथा दुर्गे सिंहव्याघ्रभयादिषु। श्मशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यतः। दुर्गा पातु सदा देवी आर्या पातु सदा शिवा। प्रभा पातु महेशानी गगने पातु सर्वदा। नन्दिनी पातु सततं मुद्रा पातु सदा मम। कृत्तिका पातु सततं मया पा सर्वदावतु। प्रभा पातु महामाया माया पातु सदा मम। नन्दिनी पातु सततं सुप्रभा सर्वदावतु। विजया पातु सर्वत्र देव्याङ्गे नमशक्तयः। शक्तयः पातु सततं मुद्रा पातु सदा मम। जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा। डाकिन्या पातु सततं सिद्धा पातु सदा मम। सर्वत्र सर्वदा पातु देवी महिषमर्दिनी। इति ते कवचं दिव्यं कथितं सर्वकामदं। यत्र तत्रेण वक्तव्यं गोपितव्यं प्रयत्ततः। गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं। सर्वत्र सुलभा विद्या कवचं दुर्लभं महत्। शठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनाङ्गे शक्तिरिक्ताङ्गे क्रूरे मिथ्यातिभाषिणी। नस्तव्यं दर्शये दिव्यं कवचं सुरदुर्लभं। यत्र तत्र न वक्तव्यं शङ्करेण च भाषितं। तत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयक्रमात्। मन्त्रा परामुखायान्ति शापं दत्त्वा सुदारुणम्। अशुभं च भवेत् तस्य तस्माद्यत्रेण गोपतेद। गोरोचने कुङ्कुमेन भूर्जपत्रे महेश्वरे। लिखित्वा शुभयोगेन ब्रह्मेन्द्रे वैधृतौ तथा। युष्मासिद्धयोगे च बालवे कौपले विपा। वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ। उत्तरात्र योगेषु तथा पूर्वात्रजेषु च अश्विभ्यां वाथ रोहिण्यां तृतीयां नवमे तिथौ। अष्टम्यां च चतुर्दश्यां षष्ट्यां वा पञ्चमी तिथौ। अमयां वा पूर्णिमायां निशायां प्रान्तरे तथा एकलिङ्गे श्मशाने च शून्यगारे शिवालये। गुरूणां वैष्णवैर्वापि स्वयंभू कुसुमैस्तथा। शुक्लैर्वा रक्तकुसुमैश्च चन्दले रक्तसंयुतैः शवाङ्गारार्चिता वस्त्रे लिखित्वा धारयेत् पुनः। तस्य सर्वार्थसिद्धिः स्यात् शङ्करेण वभाषितम्। कुमारीं पूजयित्वा च देवीसूक्तं निवेद्य च पठित्वा पूजयेन् विद्वान् धनवेदान् वेदपारगान्। अखेटकमुखाख्यानं कुमार्येव निनत्रयम्। तदा धारेन्महारक्षां कवचं सर्वकामदं। नाधयो व्याधयत्तस्य दुःखशक्तेर्भयं क्वचित्। वादिमुको भवेद्दृष्ट्वा राजा च सेवकायते। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेद्धविष्यासि रात्रौ शक्तिपरायणः। षट्सहस्रप्रमाणेन प्रत्यहं प्रजये सदा। षड्मासैर्वा त्रिभिर्मासैर्विबद्धो भवति ध्रुवम्। अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात्। आरोग्ये बलवांश्चैव राजाता दासतामियात्। रजस्वलाभगे नित्यं जपद् विद्वांसमाहितः। एवं वः कुरुते धीमान् स एवं श्री सदाशिवः। इति श्रीविश्वसारतन्त्रे महिषामर्दिन्यां कवचं सम्पूर्णम्। ॐ महिषमर्दिन्या कवचस्य भगवान् महाकाल ऋषिः। अनुष्टुप्छन्दः। आद्याशक्तिः। महिषमर्दिनी देवता। चतुर्वर्गफलाप्त्यर्थे विनियोगः। अथ वक्षे महेशानि कवचं सर्वकामदं। यस्य प्रसादमासाद्य भवेत् साक्षात् सदाशिवः। ओंकारो पूर्वमुच्चार्य मन्त्रे मन्त्रस्य सिद्धये प्रपठेत् कवचं नित्यं मन्त्रवर्णस्य सिद्धये। क्लीं पातु मस्तके देवी कामिनी कामदायिनी। मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी। हिकारे पातु वदने हिङ्गुलासुरनायिका। शकारे पातु मां श्वेता जिह्वायां चापराजिता। मकारे पातु मां देवी मर्दिनी सुरनायिका। दिकारे पातु मां देवी सावित्री फलदायिनी। निकारे पातु मां नित्यां हृदये पाशपार्श्वयोः। नाभोलिङ्गे गुदे कण्ठे कर्णयोस्पृष्ठयोस्तथा। शिखायां कवचे पातु मुष्वजङ्घायुगे तथा। सर्वाङ्गे पातु मां स्वाहा सर्वशक्तिसमन्विता। कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी। दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी। मर्दिनी पातु मां सततं मर्दिनी रक्षये सदा। राजस्थाने तथा दुर्गे सिंहव्याघ्रभयादिषु। श्मशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यतः। दुर्गा पातु सदा देवी आर्या पातु सदा शिवा। प्रभा पातु महेशानी गगने पातु सर्वदा। नन्दिनी पातु सततं मुद्रा पातु सदा मम। कृत्तिका पातु सततं भयापा सर्वदावतु। प्रभा पातु महामाया माया पातु सदा मम। नन्दिनी पातु सततं सुप्रभा सर्वदावतु। विजया पातु सर्वत्र देव्याङ्गे नमशक्तयः। शक्तयः पातु सततं मुद्रा पातु सदा मम। जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा। डाकिन्या पातु सततं सिद्धा पातु सदा मम। सर्वत्र सर्वदा पातु देवी महिषमर्दिनी। इति ते कवचं दिव्यं कथितं सर्वकामदं। यत्र तत्रेण वक्तव्यं गोपितव्यं प्रयत्ततः। गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं। सर्वत्र सुलभा विद्या कवचं दुर्लभं महत्। शठाय भक्तिहीनाय निन्दकाय महेश्वरे। न्यूनाङ्गे शक्तिरिक्ताङ्गे क्रूरे मिथ्यातिभाषिणी। नस्तव्यं दर्शये दिव्यं कवचं सुरदुर्लभं। यत्र तत्र न वक्तव्यं शङ्करेण च भाषितं। तत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयक्रमात्। मन्त्रा परामुखायान्ति शापं दत्त्वा सुदारुणम्। अशुभं च भवेत् तस्य तस्माद्यत्रेण गोपतेद। गोरोचने कुङ्कुमेन भूर्जपत्रे महेश्वरे। लिखित्वा शुभयोगेन ब्रह्मेन्द्रे वैधृतौ तथा। युष्मा सिद्धयोगे च बालवे कौपले विपा। वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ। उत्तरात्र योगेषु तथा पूर्वात्रयेषु च। अश्विभ्यां वाथ रोहिण्यां तृतीयां नवमे तिथौ। अष्टम्यां च चतुर्दश्यां षष्ट्यां वा पञ्चमी तिथौ। अमयां वा पूर्णिमायां निशायां प्रान्तरे तथा। एकलिङ्गे श्मशाने च शून्यगारे शिवालये। गुरूणां वैष्णवैर्वापि स्वयंभूकुसुमैस्तथा। शुक्लैर्वा रक्तकुसुमैश्च चन्दले रक्तसंयुतैः। शवाङ्गारार्चिता वस्त्रे लिखित्वा धारयेत् पुनः। तस्य सर्वार्थसिद्धिः स्यात् शङ्करेण वभाषितं। कुमारीं पूजयित्वा च देवीसूक्तं निवेद्य च। पठित्वा पूजयेन् विद्वान् धनवेदान् वेदपारगान्। अखेटकमुखाख्यानं कुमार्येव निनत्रयम्। तदा धारेन्महारक्षां कवचं सर्वकामदं। नाधयो व्याधयत्तस्य दुःखशक्तेर्भयं क्वचित्। वादिमुको भवेद्दृष्ट्वा राजा च सेवकायते। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेद्धविष्यासि रात्रौ शक्तिपरायणः। षट्सहस्रप्रमाणेन प्रत्यहं प्रजये सदा। षड्मासैर्वा त्रिभिर्मासैर्विबद्धो भवति ध्रुवम्। अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात्। आरोग्ये बलवांश्चैव राजाता दासतामियात्। रजस्वलाभगे नित्यं जपति विद्वां समाहितः। एवं वः कुरुते धीमान् स एवं श्री सदाशिवः। इति श्री विश्वसारतन्त्रे महिषामर्दिन्यां कवचं सम्पूर्णम्। ॐ महिषमर्दिन्या कवचस्य भगवान् महाकाल ऋषिः। अनुष्टुप्छन्दः। आद्याशक्तिः। महिषमर्दिनी देवता। चतुर्वर्गफलाप्त्यर्थे विनियोगः। अथ वक्षे महेशानि कवचं सर्वकामदं। यस्य प्रसादमासाद्य भवेत् साक्षात् सदाशिवः। ओंकारो पूर्वमुच्चार्य मन्त्रे मन्त्रस्य सिद्धये। प्रपठेत् कवचं नित्यं मन्त्रवर्णस्य सिद्धये। क्लीं पातु मस्तके देवी। कामिनी कामदायिनी। मकारे पातु मां देवी चक्षुर्युग्मं महेश्वरी। हिकारे पातु वदने हिङ्गुलासुरनायिका। शकारे पातु मां श्वेता जिह्वायां चापराजिता। मकारे पातु मां देवी मर्दिनी सुरनायिका। दिकारे पातु मां देवी सावित्री फलदायिनी। निकारे पातु मां नित्यां हृदये पाशपार्श्वयोः। नाभोलिङ्गे गुदे कण्ठे कर्णयोस्पृष्ठयोस्तथा। शिखायां कवचे पातु मुष्वजङ्घायुगे तथा। सर्वाङ्गे पातु मां स्वाहा सर्वशक्तिसमन्विता। कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिनी। दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिनी। मर्दिनी पातु मां सततं मर्दिनी रक्षये सदा। राजस्थाने तथा दुर्गे सिंहव्याघ्रभयादिषु। श्मशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यतः। दुर्गा पातु सदा देवी आर्या पातु सदा शिवा। प्रभा पातु महेशानी गगने पातु सर्वदा। नन्दिनी पातु सततं मुद्रा पातु सदा मम। कृत्तिका पातु सततं भयापा सर्वदावतु। प्रभा पातु महामाया माया पातु सदा मम। नन्दिनी पातु सततं सुप्रभा सर्वदावतु। विजया पातु सर्वत्र देव्याङ्गे नवशक्तयः। शक्तयः पातु सततं मुद्रा पातु सदा मम। जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा। डाकिन्या पातु सततं सिद्धा पातु सदा मम। सर्वत्र सर्वदा पातु देवी महिषमर्दिनी। इति ते कवचं दिव्यं कथितं सर्वकामदं। यत्र तत्रेण वक्तव्यं गोपितव्यं प्रयत्ततः। गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं। सर्वत्र सुलभा विद्या कवचं दुर्लभं महत्। शठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनाङ्गे शक्तिरिक्ताङ्गे क्रूरे मिथ्यातिभाषिणी। नस्तव्यं दर्शये दिव्यं कवचं सुरदुर्लभं। यत्र तत्र न वक्तव्यं शङ्करेण च भाषितं। तत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयक्रमात्। मन्त्रापरामुखायान्ति शापं दत्त्वा सुदारुणम्। अशुभं च भवेत् तस्य तस्माद्यत्रेण गोपतेद। गोरोचने कुङ्कुमेन भूर्जपत्रे महेश्वरे। लिखित्वा शुभयोगेन ब्रह्मेन्द्रे वैधृतौ तथा। युष्मा सिद्धयोगे च बालवे कौपले विपा। वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ। उत्तरात्रयोगेषु तथा पूर्वात्रयेषु च। अश्विभ्यां वाथ रोहिण्यां तृतीयां नवमे तिथौ। अष्टम्यां च चतुर्दश्यां षष्ट्यां वा पञ्चमी तिथौ। अमयां वा पूर्णिमायां निशायां प्रान्तरे तथा। एकलिङ्गे श्मशाने च शून्यगारे शिवालये। गुरूणां वैष्णवैर्वापि स्वयंभूकुसुमैस्तथा। शुक्लैर्वा रक्तकुसुमैश्च चन्दले रक्तसंयुतैः। शवाङ्गारार्चिता वस्त्रे लिखित्वा धारयेत् पुनः। तस्य सर्वार्थसिद्धिः स्यात् शङ्करेण वभाषितं। कुमारीं पूजयित्वा च देवसूक्तं निवेद्य च। पठित्वा पूजयेन् विद्वान् धनवेदान् वेदपारगान्। अखेटकमुखाख्यानं कुमार्येव निनत्रयम्। तदा धारेन्महारक्षां कवचं सर्वकामदं। नाधयो व्याधयत्तस्य दुःखशक्तेर्भयं क्वचित्। वादिमुखो भवेद्दृष्ट्वा राजा च सेवकायते। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेद्धविष्यासि रात्रौ शक्तिपरायणः। षट्सहस्रप्रमाणेन प्रत्यहं प्रजयेत् सदा। षड्मासैर्वा त्रिभिर्मासैर्विबद्धो भवति ध्रुवम्। अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात्। आरोग्ये बलवांश्चैव राजा दासतामियात्। रजस्वलाभगे नित्यं जपति विद्वां समाहितः। एवं वः कुरुते धीमान् स एवं श्री सदाशिवः। इति श्री विश्वसारतन्त्रे महिषामर्दिन्यां कवचं सम्पूर्णम्।